समर्पयामि मुखे आचमनीयं जलं समर्पयामि सर्वाङ्गेष्णानीयं जलं समर्पयामि ॐ मातसमाजतनयाः सर्वभूताः समृद्धं बृहदाजं वसोस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च ये सर्वाङ्गेष्णानीयं जलं समर्पयामि अथ पञ्चामृतस्नानः ॐ महापञ्चनद्याः सरस्वती मपियन्ति सहस्रोदशः सरस्वती तु पञ्चधाशो देशे भवसरितः च मे रसश्च मे घृतां च मे मधुश्च मे तिश्च मे कृष्टिश्च मे वृत्तिश्च मे जयत्रं च औद्विद्यं च मे जगेन कल्पन्तं ॐ शुद्धबालः सर्वशुद्धबालः मणिवालश्चयाश्विनः श्वेतः श्वेताक्षो अरुणस्ते रुद्राय पशुपतये कैडाय मा अवलिप्ता रुद्रा नभोरूपाः पारजन्यः शुद्धोदकस्नानं समर्पयामि।